प्रधानमंत्री नरेंद्र मोदी कृतवान् उच्चस्तरीयोपवेशनं, यस्मिन् कोविड-19 महामारी विरुध्य सूच्यौषधीकरण निरीक्षणानि स्वास्थ्यसम्बन्धी संसाधनानि दृढीकरणाय सबलम् आह टीकाकरणस्य स्थितौ विचारविमर्शाय विहितस्य उच्चस्तरीयोपवेशनस्य अध्यक्षतां कृतवान्। केन्द्रीय स्वास्थ्य मंत्री डॉक्टर हर्षवर्धन आह यत् भारते जुलाई मासस्य अन्तं यावत् सूच्यौषधस्य 60.150 कोटि ततो अनन्तरं डिसेम्बर् मासान्तं यावच्च 16,200 कोटि औषधं प्राप्स्यन्ति। स्वास्थ्य मंत्रालयेन स्टेरॉयड इत्यस्य अधिकप्रयोगाय प्रतिषिद्धम् एम्स निदेशक रणदीप गुलेरिया मधुमेह रोगिभ्यः संक्रमण संभावनां व्यक्तीकृतवान्। प्रधानमंत्री नरेंद्र मोदी उच्चस्तरीयोपवेशने चक्रवातेन उत्पन्नां स्थितिं सम्मुखीकर्तुं विहिताः सज्जाः समीक्षितवान्। समीक्षोपवेशनानन्तरं प्रधानमन्त्रिणा वरिष्ठाः अधिकारिणः निर्दिष्टाः। पूर्व मध्य अरब सागरस्य उपरि तौकते चक्रवातः गते 6 होरावधौ प्रायः प्रतिहोरा 12 किलोमीटर मितात्मक गत्या अग्रेसरणं विधाय उत्तरस्यां दिशि गंभीरं चक्रवातिक झंझावातत्वेन परिवर्तितः। इस्राएल फिलिस्तीनयोः मध्ये संघर्षनावरोद्धुं पारयति। इस्राएल देशस्य सेना गाजायां 12 भवनात्मक प्रासादम् एकं संलक्ष्य ध्वस्तीकृतवती। अभिवादये, अहमस्मि हेमलता। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः विस्तृतीकृताः। देशे कोरोना महामार्याः द्वितीय लहर्या उत्पन्नां स्थितिं तत्सम्मुखीकरणाय प्रकल्पिताः सज्जाः च समीक्षितुं प्रधानमन्त्री नरेंद्र मोदी ह्यः एकम् उच्चस्तरीयम् उपवेशनम् आकारितवान्। अत्र उपवेशने प्रधानमन्त्रिणा उक्तं यत् ग्रामीणक्षेत्रेषु गृहे गृहे निरीक्षणं भवेत्, अपि च ग्रामेषु स्वास्थ्यसुविधासु वृद्धिः अपि यथा स्यात् तथा करणीयम्। प्रधानमंत्री परीक्षणवर्धनया प्राह प्रधानमंत्री ग्रामेषु स्वास्थ्यसुविधाः संवर्ध्येरन्। प्रधानमंत्री प्रतिगृहं परीक्षणवीक्षणयोः ध्यानं स्यात्। प्रधानमंत्री ग्रामीणक्षेत्रेषु प्राणवायुपूर्तये उचितवितरणं स्यात्। प्रधानमंत्री केषुचित् राज्येषु अनुपयुक्तचिकित्साशय्यानां वार्तासु गंभीरं वैज्ञानिकविशेषज्ञानां मार्गदर्शने देशः कोविड-19 रोगं विरुध्य युध्यते। देशे कोरोना सूच्यौषधस्य वृद्धये सततं प्रयासः क्रियते। प्रधानमन्त्रिणा नरेंद्र मोदिना टीकाकरणविषये चर्चा कृता। केन्द्रसर्वकारेण आत्मनिर्भर भारत अभियानस्य तृतीयचरणस्य अन्तर्गते कोविड सुरक्षा अभियानस्य आरम्भः कृतः। प्रधानमन्त्रिणा नरेंद्र मोदिना टीकाकरणस्य गतिः तीव्रीकर्तुं निर्देशितः यत् अधिकारिणः राज्यैः साकं मिलित्वा कार्यं कुर्युः। कोविड सुरक्षा अभियानस्य अन्तर्गते प्रशासनेन देशे सूच्यौषध उत्पादनं तीव्रीकर्तुं 3 प्रशासन उपक्रमेभ्यः सहायता प्रदातुं निर्णयः कृतः। कोरोना महामारीं विरुध्य अनुवर्तमाने संघर्षे एकतः सर्वाणि राज्यानि विपरीत परिस्थितिम् अवलोक्य स्वरणनीतिं परिवर्तनं कुर्वन्ति। अपरतः केन्द्रशासनं यथाशक्ति राज्येभ्यः सर्वसम्भवसहायताः उपपादयति। अस्मिन् एव क्रमे असम शासनेन पूर्णरोधादेशम् अभिलक्ष्य कतिपयाः नूतनाः कठोरनियमाः प्रवर्तिताः। अपि च निर्धनानां त्वरितसहायतार्थम् अपि नूतनाः घोषणाः कृता। अपरतः उत्तरप्रदेशे आंशिकरोधादेशः वर्धितः। सम्प्रति मे मासस्य 24 दिनाङ्कं यावत्
अयं रोधादेशः अनुवर्तिष्यते। तत्रैव भारतीय रेल विभागः अनारतं देशस्य विभिन्न प्रान्तेषु प्राणवायु प्रापणे निरतः अस्ति। रेल विभागेन अधुनावधि राज्येभ्यः 500 प्राणवायु वाहियानैः 700-800 मीट्रिक टन परिमितात् अपि अधिकस्य प्राणवायोः आपूर्तिः कृता अस्ति। केन्द्रीय स्वास्थ्य मंत्री डॉक्टर हर्षवर्धन आह यत् भारते जुलाई मासस्य अन्तं यावत् सूच्यौषधस्य 60.150 कोटि ततो अनन्तरं डिसेम्बर मासान्तं यावच्च 16,200 कोटि औषधयः प्राप्स्यन्ति। तस्य उत्पादनाय सर्वकारस्य वित्तीय सहयोगेन प्रतिमासं 10 कोटि औषधयः सज्जिताः क्रियन्ते। स्वास्थ्य मंत्रालयस्य अनुसारेण देशे कोरोना संक्रमणात् स्वस्थीभूतानां प्रातिशत्ये वृद्धिः अवलोक्यते। अथ च विगत दिनेषु सक्रियसंख्या अपि क्षीयते। देशस्य 11 राज्येषु 1,00,000 अधिकाः संक्रान्ताः सक्रियाः सन्ति। तेषां च 80% केवलं 12 राज्येषु एव अस्ति। 8 राज्येषु 50,000 लक्षं यावत् सक्रियसंख्या अस्ति। 17 राज्येषु च 50,000 अपि अल्पाः संक्रान्ताः सन्ति। स्वास्थ्य मंत्रालयः उक्तवान् यत् सर्वकारद्वारा स्थानीयस्तरे संक्रमणम् अपास्तुं यत्नो विधीयते। पिछले ऑलमोस्ट 4 से 5 दिनों में हम देखते हैं कि हमारे रिकवर्ड केसेस एक्टिव केसेस से बढ़कर आ रहे हैं और हमारी एवरेज वीकली रिकवरी में भी 11% इम्प्रूवमेंट हुआ है। 75% हमारे केसेस अभी भी 10 स्टेट से आ रहे हैं और 80% एक्टिव केसेस 12 स्टेट्स में हैं। 1 लाख से अधिक एक्टिव केसेस अभी 11 स्टेट्स में हैं। 50,000 से 1 लाख एक्टिव केसेस 8 स्टेट्स में पाए जा रहे हैं और 17 स्टेट्स ऐसी हैं जहां 50,000 से कम एक्टिव केसेस हैं। देशः कोरोना महामार्या सह अनारतं युध्यते। अत्रान्तरे गतेषु कतिपय दिनेषु देशे ब्लैक फंगस रोगस्य अनेकानि प्रकरणानि समक्षम् आगतानि। एतद्विषये स्वास्थ्य मंत्रालयेन उक्तं यत् अयं वायौ भूमौ च प्राप्यते। अखिल भारतीय आयुर्विज्ञान संस्थानस्य निदेशकः रणदीप गुलेरिया अवदत् यत् कोविड प्रकरणतः पूर्वं ब्लैक फंगस प्रकरणानि विरलतया एव प्राप्यन्ते। तेन उक्तं यत् ये मधुमेह पीडिताः सन्ति अथवा येषां रोग प्रतिरोधक क्षमता समीचीना नास्ति ते अनेन ब्लैक फंगस रोगेण ग्रस्ताः भवन्ति। माइकोसिस एक फंगल इन्फेक्शन है। इसके जो स्पोर्स हैं इस फंगस के वो मिट्टी में भी पाए जाते हैं, हवा में भी पाए जाते हैं, कुछ हद तक ये कहते हैं कि फूड में भी पाए जाते हैं। लेकिन ये फंगस जो है लो विरुलेंस है, यूजली इन्फेक्शन नहीं करता है। और अगर हम कोविड से पहले की बात करें तब भी ये फंगल इन्फेक्शन देखा जाता था, लेकिन इसकी इंसिडेंस बहुत कम थी और रेयर इन्फेक्शन था। उन लोगों में देखा जाता था जिनकी शुगर बहुत ज़्यादा है, डायबिटीज़ अनकंट्रोल्ड है, या जिनको ट्रांसप्लांट हुआ और फिर वो इम्यूनोसप्रेसेंट ड्रग्स पे जिससे उनकी इम्यूनिटी कम है, या कैंसर के ऐसे पेशेंट्स हों जो कीमोथेरेपी पे हैं। आम लोगों में ये यूजली नहीं पाया जाता था, तो इसलिए नई बीमारी नहीं है। जवाहरलाल नेहरू विश्वविद्यालयेन विगते शैक्षिक सत्रे आयुर्वेद जीवविज्ञान विषये BSc MSc इत्यनयोः समन्वितः पाठ्यक्रमः अन्तर्विषयक कार्यक्रमान्तर्गतम् आरब्धः। एतद् विषयकैः छात्रैः कश्चन रोचकः कोरोना समवधानता सन्देशः निर्मितः। निश्चयेन अयं प्रशंसनीयः पदक्रमः। प्राणवायुयन्त्रं धारणस्य अपेक्षया मुखावरणं सम्यक्तया सन्धारयन्तु। सूच्यौषधानन्तरम् अपि मुखावरणम् आवश्यकम्। भवन्तु गृहजनैः समयं यापयन्तु। त्रासं मा करोतु, वयं मिलित्वा संघर्षं करिष्यामः। सामाजिकदौर्यानुपालनं कुर्वन्तु, अन्तर्जालीयमाध्यमेन च संयुक्ताः भवन्तु। अद्यतनसमये ध्यानमेव सर्वोत्तमम् उद्वेगमोचकम् अस्ति।
भव। कोरोना योद्धानाम् उत्साहं वर्धयताम्। भवन्तः प्रार्थयन्ते यत् कोविड सूच्यौषधम् अवश्यं स्वीकुर्वन्तु, असावधानतां नैव आचरन्तु। औषधम् अपि सावधानता अपि। प्रधानमंत्री नरेंद्र मोदी उच्चस्तरीय उपवेशने चक्रवातेन उत्पन्नां स्थितिं सम्मुखीकर्तुं विहिताः सज्जाः समीक्षितवान्। समीक्षोपवेशन अनन्तरं प्रधानमन्त्रिणा वरिष्ठाः अधिकारिणः निर्दिष्टाः यत् राज्यशासनैः नागरिकाः सुरक्षितस्थानेषु प्रापणीयाः इत्येतदर्थं सर्वसम्भवोपायाः करणीयाः। पूर्व मध्य अरब सागरस्य उपरि तौकते चक्रवातः होरावधौ प्रायः प्रतिहोरा 12 किलोमीटर मितात्मक गत्या अग्रेसरणं विधाय उत्तरस्यां दिशि गंभीरं चक्रवातिक झञ्झावातत्वेन परिवर्तितः। आगामिषु कतिपय होरासु अयं भूयोऽपि भयङ्करः भविष्यति इति सम्भाव्यते। पुनश्च अयं 18 दिनाङ्के गुजरात तटं प्राप्स्यति। इस्राएल फिलिस्तीनयोः मध्ये संघर्षनावरोद्धुं पारयति। इस्राएल देशस्य सेना गाजायां 12 भवनात्मक प्रासादम् एकं संलक्ष्य ध्वस्तीकृतवती। तस्मिन् हि प्रासादे एसोसिएटेड प्रेस अल जजीरा मीडिया संस्थानस्य कार्यालयः आसीत्। लब्धसूचनानुसारं प्रासादपतिः विस्फोटविषयिणीं सूचनां कृतवान्, यतो जनाः अचिरात् बहिः भूताः। प्रासादश्च पूर्णतया रिक्तीकृतः। एतद् घटनाविषये इस्रायली सेना तत्कालं न कामपि टिप्पणीम् अकरोत्। प्रिय दर्शकाः, वैश्विकसूचना ज्ञानविज्ञान संवलितः एतत् क्रमिकः वार्तावली कार्यक्रमः यथाशक्यम् अद्य प्रातः 9:30 प्रसारयिष्यते। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।